ഓം നമോ വെങ്കടേശാ അന്തർക്ക് നമസ്കാരം ഈഡി ശ്രീ ആയ പട്ടം ഓ ശ്രീരാഘവാസീരുഹ ഭൃംഗരാജം സീതഃ പ്രി വച്ചോനിചയാമോദം കാരുണ്യപൂർണഹൃദയം മുദിതംഗം भक्ता हनुमन्तमीडे हनुमन्त यो हस्करस्य सविधे विविधा दपेटीम् आम्नाय कोटिमतिश्यातमनोविलासात् शिष्यात्मनैव गतवान् श्रितबोधनाथम् तम् ब्रह्मचारिणमहं हनुमन्तमीडे यो रामकार्यकरणे सकलप्रचारः तद्रामकीर्तनपटिष्ठवचोभिरामः तत्तत्त्वजल्पनपरस्तदतिप्रसन्नः तम् भक्तबोधनघनम् हनुमन्तमीडे प्राणावसिष्ठरघुनाथसहोदरस्य प्राणप्रयोजनपितामहमौषधेभ्यः ब्रह्मेन्द्ररुद्रपरमाद्भुतकार्यचर्यम् भक्तौ गबोधनघनं हनुमन्तमीडे भक्तौ गबोधनघनं हनुमन्तमीरे यस्तत्त्ववेत्ता रघुनन्दनस्य यस्तत्त्वबोधा रघुनन्दनस्य यस्तत्त्वयुक्ता रघुनन्दनस्य तम् देवदेवम् हनुमन्तमीडे तम् देवदेवम् हनुमन्तमीडे यो भूद्रसायनमहागमपार दृश्वा यो भूदनन्त यो भूतखण्डफलतारकतत्त्ववेदी ेवं हनुमन्तमीरे तं देवदेवमनघं हनुमन्तमीरे नवव्याकरणान्यूनप्रज्ञाधारो जितेन्द्रियः लङ्कालङ्कारलुण्टाक हनुमान् सदा श्रीरामायणमूलमन्त्रमखिलम् यो वेति बोधुम् जपन् श्रीरामायणधर्मतन्त्रमखिलम् यो वेति वक्तुम् पठन् श्रीरामायण गृह्यसूत्रमखिलम् यो वेति कर्तुं वसन् तं देवम् हनुमन्तमञ्चितधियम् భజే తం దేవం హనుమంత మంచి భజే ఇది శ్రీ ఆంజనేయ పటలం సంపూర్ణ మా ఛానల్ను సబ్స్క్రైబ్ చేసుకోనట్లయితే ప్లీజ్ సబ్స్క్రైబ్ ప్లీజ్ లైక్ షేర్ కామెంట్ మరిన్ని శ్లోకాలతో నెక్స్ట్ వీడియోలో కలుద్దాం ధన్యవాదములు